वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः येनाक्षरसमाम्नायं no forgot I'm sorry I'll skip that. If you want to say, you can say, Bhagini. Bhavati. Madhumati Bhagavati Bhavati Ukta. Have some water, Bagni. Hmm? Ma'am, you have some Yeah, water. I'll go get some. क्षम्यतां महोदय सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ क्षम्यतां महोदय. चिन्ता मास्तु भगिनि. भवती जलं पीतवती वा? Yeah. गतसप्ताहे वयम् अङ्गस्य विषये पठितवन्तः. एतदेव समीकरणम्, इक्वेशन्. एतत् स्मर्तव्यं. धातुः योगः विकरणप्रत्ययः योगः तिङ् प्रत्ययः किं भवति? तिङन्तरूपं भवति, क्रियापदं सिद्ध्यति. अत्र अङ्गम् इत्युक्ते किं? प्रत्ययात् पूर्वं यदस्ति तदेव अङ्गम्. अत्र प्रत्ययः द्वयमस्ति. विकरणप्रत्ययः एकः प्रत्ययः, तिङ् प्रत्ययः द्वितीयः प्रत्ययः. अतः विकरणप्रत्ययात् पूर्वं यदस्ति तदेव विकरणप्रत्ययस्य अङ्गम्. अत्र विकरणप्रत्ययात् पूर्वं धातुः अस्ति, अतः धातुः एव विकरणप्रत्ययस्य अङ्गम्. तादृशं तिङ् प्रत्ययात् पूर्वं धातुः विकरणप्रत्ययः द्वयमपि अस्ति. अतः तिङ् प्रत्ययस्य अङ्गम् इत्युक्ते धातुः विकरणप्रत्ययः द्वयमपि तिङ् प्रत्ययस्य अङ्गम्. अत्र इदानीं पृथक् पृथक् कुर्मः. आदौ धातुः स्वीकुर्मः. धातुः द्विविधा अस्ति, अजन्तं हलन्तम् इति. तत्र अङ्गे, अजन्त अङ्गे हलन्त अङ्गे तत्र मुख्यकार्यं भवति, गुणकार्यम् इति एकं मुख्यकार्यं भवति. अजन्ते अजन्तम् इत्युक्ते किं? धातोः अन्ते स्वरः अस्ति चेत् अजन्तम्. उदाहरणं भू, डी, तत्र ऊकारः अस्ति अन्ते, डी इत्युक्ते ईकारः अस्ति अन्ते, स्वरः अस्ति. अतः अजन्तम् इत्युक्ते धातोः अन्ते स्वरः भवति. तत्र गुणकार्यं भवति. सर्वेषु स्वरेषु गुणकार्यं न भवति. केवलम् अजन्त अङ्गे इकारः ईकारः उकारः ऊकारः ऋकारः ऋकारः एतेषु गुणः भवति. ईकारस्थाने किं भवति? कः वर्णः आदेशः भवति? ए. उकारः ऊकारः अस्ति चेत् ओ. ऋकारः ऋकारः अस्ति चेत् अतः अर्. अतः ए ओ अर् ते एव आदेशः भवति.
अत्र तादृशं हलन्तम् इत्युक्ते धातोः अन्ते व्यञ्जनं भवति, किन्तु गुणकार्यं सर्वदा स्वरे एव भवति। अतः हलन्ते उपधावर्णः, उपधावर्णः इत्युक्ते अन्तिमवर्णात् पूर्वं यः वर्णः अस्ति सः एव उपधावर्णः। उदाहरणार्थं पट् धातुः, तत्र पकारः अस्ति, अकारः अस्ति, टकारः अस्ति। टकारः अन्ते अस्ति इति कारणेन हलन्तं, धातोः अन्ते टकारः अस्ति अतः हलन्तं। किन्तु तस्मात् पूर्वम् अकारः अस्ति, अतः तस्मिन् स्थाने एव किञ्चित् पटः किमपि अन्य उदाहरणं स्वीकुर्मः, तत्र गुणकार्यमेव न भवति। अतः आम्, किं रुह् धातुः, किं भगिनि? ह्रस्व आकारः, अतः गुणः न भवति। रुह् धातुः स्वीकुर्मः। रुह्, अत्र रेपः अस्ति, उकारः अस्ति, हकारः अस्ति। तत्र हकारात् पूर्वम् उकारः अस्ति, उपधावर्णः, अतः तस्मिन् स्थाने गुणः भवति। ऊकारस्य स्थाने ओकारः भवति, अतः रोह् इति भवति अङ्गम्। तदनन्तरं वयं विकरप्रत्ययं योजयित्वा तिङ्प्रत्ययं योजयित्वा रोहति इति भवति। अतः गुणकार्यम् इत्युक्ते केवलं स्वरे एव भवति। अजन्तम् अङ्गे अन्ते भवति, हलन्तम् अङ्गे उपधावर्णे भवति। तदनन्तरम् अजन्तम् इत्युक्ते तत्र ह्रस्व दीर्घः द्वयमपि भवति, इकारः उकारः ऋकारः, दीर्घः ह्रस्वः, किन्तु हलन्ते केवलं ह्रस्वः एव भवति। मुख्यभेदः तदेव। तदनन्तरं तत्र विकरणप्रत्ययस्य अङ्गस्य विषये तावदेव। द्वितीय अङ्गं तिङ् प्रत्ययः अस्ति, तत्र धातुः विकरणप्रत्ययः द्वयः अपि तस्य अङ्गं भवति। क्षम्यतां महोदय, एकः सन्देहः भवती उक्तवती हलन्तधातूनां विषये ह्रस्व हलन्तम् एवं भवति अन्ते। ओके, उपधावर्णः ह्रस्वः एव भवति। ओके, उपधावर्णः ह्रस्व एव भवति, उपधावर्णः न अन्तिमवर्णः। ओके, अन्तिमवर्णः स्वरः अस्ति चेत् अजन्तं किल। अस्तु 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 अस्तु, तत्रैव भेदः अस्ति। अन्ते कः वर्णः भवति, अत्र स्वरः भवति एव, द्वयस्य अजन्ते अपि भवति हलन्ते अपि भवति, किन्तु कुत्र भवति? अजन्ते अन्ते भवति, हलन्ते उपधावर्णः, उपधावर्णे स्वरः भवति। अतः तिङ् प्रत्ययस्य अङ्गम् इत्युक्ते धातुः विकरणप्रत्ययः। क्षम्यताम्, अत्र धातुः विषये इदानीम् एव वयं दृष्टवन्तः, अजन्तं हलन्तम् इति अस्ति। अनन्तरं किम् अस्ति? विकरणप्रत्ययः। विकरणप्रत्ययः अपि द्वयमस्ति, गणनिमित्ताः लकारनिमित्ताः इति अस्ति। गणनिमित्ताः इत्युक्ते तत्र 10 विकरणप्रत्ययाः सन्ति किल, तदेव गणनिमित्ताः विकरणप्रत्ययाः। लकारनिमित्ताः इत्युक्ते लकारस्य विकरणप्रत्ययः इत्युक्ते तत्र 10 गणानां विकरणप्रत्ययस्य प्रयोगः लकारेषु भवति, किन्तु सर्वेषु लकारेषु न। 10 लकाराः सन्ति, किन्तु सर्वेषु लकारेषु गणनिमित्तविकरणप्रत्ययस्य प्रयोगः न भवति। केवलं लट् लोट् लङ् विधिलिङ् एतेषु एव गणनिमित्तविकरणप्रत्ययः भवति। अतः प्रत्ययस्य गणस्य विकरणप्रत्ययः कः इति ज्ञातव्यम्। लट् लकारे, लोट् लकारे, लङ् लकारे, विधिलिङ् लकारे। अन्ये लकाराः सन्ति, लिट् लुट् लुङ् लृट् लृङ् आशीर्लिङ्। तत्र केवलं विकरणप्रत्ययः भवति, किन्तु गणनिमित्तः न। अतः गणनिमित्तविकरणप्रत्ययः तत्र न भवति। उदाहरणं लृट्
इत्यस्य विकरणप्रत्ययः स्या। सर्वेषु गणेषु विकरणप्रत्ययः स्या एव लृट् लकारे। किन्तु लट् लोट् लङ् विधिलिङ् तादृशं नास्ति। अत्र गणः कः, तस्य विकरणप्रत्ययः कः इति ज्ञात्वा एव वयं रूपं किम् इति ज्ञातुं शक्नुमः। किन्तु लृट् लकारे गणनिमित्तः नास्ति, विकरणप्रत्ययः एकः एव स्या इति, तदेव सर्वेषु धातुषु भवति। अतः गण विकरणप्रत्ययस्य ज्ञानं तत्र न आवश्यकम्। अतः एव लकारनिमित्ताः इत्युक्ते एकः एव विकरणप्रत्ययः भवति। लृट् लकारे स्या एव, तादृशं लिट् इति अस्ति चेत् आम् इत्येव तस्य विकरणप्रत्ययः। तादृशं प्रत्ययेषु लकारस्य एकः विकरणप्रत्ययः भवति। आशीर्लिङ् विकरणप्रत्ययः एव नास्ति, अतः चिन्ता मास्तु, तत्रैव भेदः। अतः लट् लोट् लङ् विधिलिङ् गणनिमित्ताः, अत्र लिट् लुट् लुङ् लृट् लृङ् आशीर्लिङ् ये सर्वे अपि लकारनिमित्ताः, लकारविकरणप्रत्ययः। तत्र दत्तम् आशीर्लिङ् न कोऽपि विकरणप्रत्ययः भवति। आशीर्लिङ् नास्ति, आशीर्लिङ् नास्ति एव। केवलं लिट् लुट् लुङ् लृट् लृङ् तेषु एव विकरणप्रत्ययः सन्ति। तदनन्तरं किमस्ति, अत्र धातुः विकरणप्रत्ययः योजयित्वा किं भवति, अङ्गं भवति। धातुः विकरणप्रत्ययः योजयित्वा अङ्गं भवति। अदन्तम् अनदन्तम् अभ्यस्तम् इति अङ्गं भवति। अत्र अदन्तम् इत्युक्ते वयं जानीमः, उदाहरणार्थं पट् धातुः, पट् योगः अत्र पट इति भवति, अन्ते अकारः श्रूयते। तादृशं दिवादिगणः इत्युक्ते नृत् इति धातुः अस्ति, तस्य विकरणप्रत्ययः यकारः। सो नृत् योगः यकारः नृत्य इति भवति, तत्रापि अन्ते अकारः श्रूयते। तुदादिगणः इत्युक्ते तत्रापि अकारः एव विकरणप्रत्ययः, अतः तुद्योगः तुदा इति भवति, अकारः श्रूयते। चुरादिः तत्रापि तादृशमेव, खत् योगः अय कथय इति भवति, अतः अकारः अन्ते श्रूयते। सर्वेषु चतुर्षु गणेषु अपि अकारः अन्ते श्रूयते। धातुः विकरणप्रत्ययः योजयित्वा अङ्गम् अन्ते अकारः श्रूयते, ह्रस्व अकारः, अतः अदन्तम् अत् अन्तम्। अत् इत्युक्ते केवलं ह्रस्व अकारः इति अर्थः। अन्ये गणाः सर्वे अपि अनदन्तम् एव, अत्र जुहोत्यादि अपि अनदन्तम् एव, किन्तु जुहोत्यादि तत्र किमपि विशिष्टकार्यं भवति, द्वित्वम् इति विशिष्टकार्यं भवति। अत्र दा इति धातुः अस्ति चेत् ददाति, दा द्विवारं भवति, अतः अभ्यस्तम् इति तस्य नाम। अतः अदन्तम् इत्युक्ते केवलं चत्वारः गणाः एव। चत्वारः गणाः जानन्ति चेत् पर्याप्तं। तत्र के धातवः भवन्ति, तेषां विकरणप्रत्ययः कः इति जानन्ति चेत् 80% आफ् द धातु वयं जानीमः। अतः द्वादिः दिवादिः तुदादिः चुरादिः एव मुख्यः गणः। किमपि संशयः अस्ति वा? न महोदय, अवगतम्। महोदय, अभ्यस्तं पुनरेकवारं एक्स्प्लेन्। अस्तु, इदानीं जानन्तु, अत्र द्वित्वं भवति। अत्र जुहोत्यादिगणे अहं तस्मिन् विषये अहम् अनन्तरं वदामि अग्रिमसप्ताहे, किन्तु इदानीं जानन्तु अभ्यासम् इत्युक्ते अत्र द्वित्वं भवति इति अर्थः। द्वित्वम् इत्युक्ते किमपि वर्णः अस्ति चेत् धातोः आदौ, उदाहरणार्थं दा धातुः ददाति, तत्र द द्विवारं भवति।
तादृशं द्वित्वं केवलं जुहोत्यादिगणे एव भवति। तादृशं बी इति धातुः, बी इत्युक्ते फियर्, भयम् अनुभवामि इति अर्थः। सो बी इत्युक्ते तस्य लट्लकाररूपं विभेति इति भवति। अत्र बकारः तृतीय वर्णः बकारः, चतुर्थवर्णः बकारः बिभेति इति भवति, तत्रापि द्वित्वं भवति। अतः तादृशं द्वित्वं भवति चेत्, किमपि वर्णः द्विवारं भवति चेत् तत्र जुहोत्यादिगणे एव भवति, तस्मिन् विषये एव अभ्यस्तम् इति नाम। वयम् अनन्तरं तस्मिन् विषये पठिष्यामः। जुहोत्यादिगणे वयं यदा पठिष्यामः तस्मिन् समये वयं तस्मिन् विषये चर्चां कुर्मः। इदानीं जानन्तु द्वित्वं भवति। तत्र किमपि वर्णः धातु आदौ अस्ति चेत् द्विवारं भवति। स्पष्टं वा भगिनी? मधुमती महोदय? धन्यवादः। चैत्रा महोदये, जयप्रिया महोदय, किमपि संशयः अस्ति वा? न भगिनी। इदानीं वयम् एकवारं पुनः परिशीलयामः। तत्र अजन्तधातुः हलन्तधातुः इत्युक्ते कः भेदः इति। तत्र अजन्तधातुः इत्युक्ते धातोः अन्ते स्वरः भवति। तत्र नी भू अन्ते किं श्रूयते? अत्र ईकारः श्रूयते, तत्र ऊकारः श्रूयते। अतः अजन्तधातुः। नी भू इत्युक्ते अजन्तधातुः। हलन्तधातुः इत्युक्ते धातोः अन्ते व्यञ्जनं भवति। उदाहरणं शुभ, वृत्, तत्र अन्ते किम् अस्ति? व्यञ्जनमेव अस्ति, अतः हलन्तधातुः। गुणः अजन्तधातौ अन्तिमवर्णे भवति। तादृशम् अत्र हलन्तधातौ उपधावर्णे भवति। अतः किमर्थम् अन्तिमवर्णे भवति चेत् तत्र एव स्वरः अस्ति। तत्र व्यञ्जने अपि तादृशमेव, अन्ते स्वरः नास्ति, अन्ते व्यञ्जनमेव अस्ति। उपधावर्णः एव स्वरः, स्वरे एव सर्वदा गुणः भवति। अतः उपधावर्णे एव भवति हलन्तधातौ। अजन्तधातुः अत्र गुणः सर्वेषु वर्णेषु न भवति। केवलम् इकारः ईकारः, उकारः ऊकारः, ऋकारः ऋकारः, तेषु वर्णेषु एव गुणः भवति। अत्र केवलं ह्रस्व, हलन्तधातौ केवलम् उपधावर्णः ह्रस्व इकारः, ह्रस्व उकारः, ह्रस्व ऋकारः अस्ति चेत् तत्र गुणः भवति। तत्र इकारः ईकारः उकारः सर्वेषु वर्णेषु गुणः भवति। तत्र इकारः ईकारः उकारः ऊकारः ऋकारः ऋकारः, किन्तु तत्र इतोपि एकं सोपानं भवति। यदा अन्तिमवर्णः इकारः ईकारः उकारः ऊकारः अस्ति चेत् किम् इत्युक्ते अत्र सन्धिकार्यं भवति। केवलं गुणकार्यं न, सन्धिकार्यमपि भवति। किन्तु ऋकारः ऋकारः भवति चेत् केवलं गुणः एव, तत्र सन्धिकार्यं किमपि नास्ति। तादृशमेव अत्र हलन्तौ अपि, हलन्तधातौ अपि ह्रस्व इकारः उकारः ऋकारः अस्ति चेत् केवलं गुणः भवति, तत्र सन्धिकार्यं न भवति। अतः सन्धिकार्यं गुणः द्वयमपि कुत्र भवति चेत् ह्रस्व इकारः दीर्घ ईकारः, ह्रस्व उकारः दीर्घ उकारः अस्ति चेत् तत्र गुणः अपि भवति, सन्धिकार्यमपि भवति। उदाहरणं पश्यामः। अत्र नी इति धातुः, नकारः योगः ईकारः, क्षम्यताम्, अत्र ईकारः अन्ते अस्ति, अतः अजन्तधातुः। ईकारः अस्ति चेत् तस्मिन् स्थाने गुणवर्णः एकारः आदेशः भवति, अतः ई स्थाने एकारः आगच्छति। तदनन्तरम् अत्र विकरणप्रत्ययः अपि भवति, तदनन्तरम् अकारः अपि भवति, अतः तत्र सन्धिकार्यं भवति।
एचोयवायावः इति सन्धिकार्यनेन ए स्थाने ऐ आदेशः भवति, अतः नै। तदनन्तरं विकरणप्रत्ययः तिङ्प्रत्ययः योजयित्वा नयति इति भवति। ऊकारः अपि तादृशमेव, किन्तु तत्र ऊ स्थाने ओ इति आदेशः भवति, तदनन्तरम् ओ स्थाने अव् इति आदेशः भवति। अतः इ इत्युक्ते ए ऐ, उ इत्युक्ते ओ अव्, तदनन्तरं भव् इति भवति, विकरणप्रत्ययः तिङ्प्रत्ययः योजयित्वा भवति। ऋकारः अस्ति चेत् तत्र केवलं गुणकार्यं सन्धिकार्यं नास्ति, अतः ऋकारस्य स्थाने अर् इति आदेशः भवति, तदनन्तरं विकरणप्रत्ययः तिङ्प्रत्ययः योजयित्वा धरति इति भवति। यथा ऋकारः अन्ते भवति चेत्, ऋकारः अन्ते भवति चेत् केवल गुणकार्यं भवति, तादृशमेव तत्र हलन्तधातौ अपि सन्धिकार्यं तत्र नास्ति। हलन्तधातौ शुभ इति धातुः स्वीकुर्मः, तत्र शकारः अस्ति, उकारः अस्ति, भकारः अस्ति। उ स्थाने आदेशः गुणवर्णः ओकारः आगच्छति, तदनन्तरं शोभ इति भवति, तदनन्तरं योजयतु विकरणप्रत्ययः अ, तिङ्प्रत्ययः ते। एतत् आत्मनेपदीरूपम् इत्यस्य कारणेन तत्र ते भवति, तीन ते, अतः शोभते। वृत् तदपि आत्मनेपदी धातुः एव, अतः वृकारः ऋकारः इति भवति, तदनन्तरं ऋकारस्य स्थाने अर् भवति, अतः वर्त् इति भवति, तदनन्तरं विकरणप्रत्ययः तिङ्प्रत्ययः योजयित्वा वर्तते इति भवति। एतदेव मुख्यः विषयः। अजन्तधातुः इत्युक्ते तत्र किं भवति, हलन्तधातुः इत्युक्ते तत्र किं भवति। पश्यन्तु एकवारं, किमपि संशयः अस्ति चेत् पृच्छन्तु। किमपि प्रश्नः अस्ति वा? अस्ति चेत् पृच्छन्तु। अस्तु, अग्रे सरेम वा? महोदय, भगिनी अत्र इकारस्य स्थाने नि धातोः, तत्र इकारस्य स्थाने एकारं कथं भवति? ऐ तु तत् ज्ञातं, तद् आदेशः भवति, एकार कथम् आगतम् इति। गुणवर्णः ईकारः, आदेशवर्णः एकारः किल? हा, आम्। अतः एव यदा उकारः ऊकारः अस्ति चेत् तत्र वो भवति। गुणवर्णः के? एकारः ओकारः अर्। ई स्थाने गुणसन्धि एकवारं स्मरन्तु, किञ्चित् सुलभः भवति। किन्तु गुणसन्धौ द्वयोः वर्णयोः स्थाने एकः वर्णः आदेशः भवति, किन्तु गुणवर्णः एतादृशमेव तत्रापि। इकारः ईकारः अस्ति चेत् एकारः आदेशः भवति, उकारः ऊकारः अस्ति चेत् ओकारः, ऋकारः ऋकारः अस्ति चेत् अर्, अतः एकारः आदेशः भवति। अत्र ईकारः अस्ति किल? किमपि संशयः अस्ति वा? जयप्रिया महोदये, न भगिनि, स्पष्टं वा? आम् भगिनि। गुणवर्णः स्मरन्तु। गुणवर्णः इकारः ईकारस्य गुणवर्णः एकारः, उकारः ऊकारस्य गुणवर्णः ओकारः,
ऋकारः ऋकारस्य वर्णः अर् स्मरन्तु इदानीं वयं गतसप्ताहे दृष्टवन्तः एकवारं पुनः तत्र द्वादिः दिवादिः तुदादिः चुरादिः एतेषु गणेषु अङ्गम् अकारान्तम् अतः एव एते चत्वारः अदन्ताः गणाः। उदाहरणं पश्यामः। अत्र वादिः तस्य धातुः पट् विकरणप्रत्ययः अकारः पट तादृशं दिवादिः कुप् तस्य धातुः यकारः विकरणप्रत्ययः अतः कुप्य तुदादिगणस्य नुद् इति धातुः अकारः विकरणप्रत्ययः नुद चुरादिः कत् योगः अय तस्य विकरणप्रत्ययः अतः कथय तत्र सर्वेषु अन्ते अकारः अस्ति अतः अदन्ताः गणाः। अतः वयम् इदानीं किं कुर्मः प्रथमगणसमूहः इत्युक्ते ये चत्वारः गणाः अदन्तगणाः प्रथमगणसमूहः इति कुर्मः। तादृशं द्वितीयगणसमूहः इत्युक्ते अन्ये गणाः सर्वे अपि अत्र अहं जुहोत्यादि अपि योजितवती अभ्यस्तं कार्यं भवति तदनन्तरम् अभ्यस्तगणः इति वयं वदामः किन्तु प्रथमतया प्रथमसोपाने प्रथमगणः इत्युक्ते अदन्तं द्वितीयगणः इत्युक्ते अनदन्तं गणः अतः ये चत्वारः गणाः अपि अदन्तं गणाः अतः प्रथमगणसमूहः इति भवति। तत्रापि वयम् इतोपि एकः विभागः कुर्मः। वादिः तुदादिः तयोः विकरणप्रत्ययः अकारः अतः तदपि एकः गणः इति स्वीकुर्मः। तत् दिवादिः चुरादिः तत्र यकारः अन्ते श्रूयते द्वयोरपि यकारः एव अन्ते अस्ति अतः तद्वितीयगणः इति स्वीकुर्मः। आदौ वादिः तुदादिः गणः तस्मिन् विषये वयं पश्यामः तदनन्तरं दिवादि चुरादि विषये वयं पश्यामः अग्रिमसप्ताहे तस्मिन् विषये। इदानीं केवलं वादि तुदादि गणस्य विषये। सो धातुः प्रथमगणे अस्ति वा षष्ठे गणे अस्ति वा इति वयं कथं ज्ञातुं शक्नुमः। अतः प्रथमगणस्य विकरणप्रत्ययः अपि अकारः इति अस्ति तुदादिगणस्य षष्ठगणस्य विकरणप्रत्ययः अपि अकारः इति अस्ति। वयं कथं भेदः कः इति ज्ञातुं शक्नुमः कस्य गणस्य धातुः इति कथं वयं ज्ञातुं शक्नुमः। तुदादिगणे गुणः न भवति। सत्यं सम्यक्। तर्हि यत्र धातुः तिङ् प्रत्ययः इत्यनयोः मध्ये अकारः एव अस्ति वयम् अत्र गुणकार्यं भवति वा इति दृष्ट्वा अत्र धात्वाङ्गे गुणः अस्ति चेत् प्रथमगणस्य धातुः इति वयं वक्तुं शक्नुमः। अतः प्रथमगणे गुणः भवति षष्ठगणे गुणः न भवति। अत्र धातुतः क्रियापदं निर्मातुं वादिगणे गुणः भवति। उदाहरणं पश्यामः। किट् इति धातुः अहं केवलं हलन्त धातुः एव स्वीकृतवती धातुम् एव स्वीकृतवती तत्रैव गुणकार्यं वयं सम्यक् रीत्या ज्ञातुं शक्नुमः। अत्र विरलः अस्ति केवलम् अजन्तधातुः इकारः विषये विरलः अस्ति अतः एव अहं हलन्तधातुं स्वीकृतवती। किट् इति धातुः तत्र किट् योगः अयोगः ति अत्र गुणः भवति इति कारणेन कि के इति भवति। केट् योगः अयोगः ति तत्र केवलं गुणकार्यं भवति हलन्तधातौ सन्धिकार्यं किमपि न भवति तस्य अवसरः एव नास्ति अतः केवलं गुणकार्यं भवति। किट् केट् इति भवति विकरणप्रत्ययः तिङ् प्रत्ययः योजयित्वा केटति। तादृशमेव पिट् इति धातुः अस्ति तत्रापि तादृशमेव पिट् योगः अयोगः ति इति भवति तदनन्तरं पिट् पेट् इति भवति पेटति। त्विष्
त्वेषति तादृशम् उकारः अस्ति चेत् हलन्तधातौ उपधावर्णः उकारः अस्ति चेत् पुष् पू स्थाने पो आगच्छति ऊ स्थाने वो अतः पू पो इति भवति तदनन्तरं पोषति विकरणप्रत्ययः तिङ् प्रत्ययः योजयित्वा पोषति तत्रापि हलन्तधातुः इत्यनेन तत्र केवलं गुणकार्यं सन्धिकार्यं नास्ति यथा स्फुट् स्फोटति शुभ शोभते तादृशं ऋकारः अस्ति चेत् हृष् अर् इति आदेशः भवति अतः ऋ स्थाने अर् भवति अतः हर्ष हर्षयोगः अयोगः ति हर्षति उदाहरणं वृत् धातुः वर्तते वृद्ध धातुः वर्धते किमपि संशयः अस्ति वा Bhagini, can you please share the previous slide just for a while? Harsh. कः अर्थः महोदये किट् किट् कः अर्थः किट् इत्युक्ते टु फ्रैटन् इति अर्थः आहा पिट् पिट् इत्युक्ते टु मेक् सौण्ड् शब्दकर्ण इति अर्थः त्विष् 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 इत्युक्ते किम् ऐ थिङ्क् टु कवर् इति अर्थः इति चिन्तयामि एकनिमिषं दृष्ट्वा एव वदामि त्विष् टु कवर् इत्येव अहं स्मरामि अत्र एकः एक्सेल् शीट् अपि अहं दर्शयिष्यामि तत्र धातवः तेषाम् अर्थः अपि तत्र अस्ति अस्तु अस्तु महोदय एकनिमिषं Thank you. अहं गूगल् डाक्स् अपि कृतवती तत्र नोट् स्लैड् सर्वमपि अहं स्थापयिष्यामि त्विष् इत्युक्ते टु ग्लो टु शैन् इति अर्थः यथा प्रकाशते काश् इत्युक्ते अपि टु ग्लो टु शैन् इति अर्थः तदनन्तरं राजते राज् इति धातुः तस्यापि तादृशमेव अतः त्विष् इत्युक्ते टु ग्लो टु शैन् इति अर्थः अत्र पोषति इत्युक्ते नरिश्मेण्ट् पोषणम् अम्बा पोषणं करोति शिशुं पोषयति पोषति स्फुट् इत्युक्ते टु बर्स्ट् बर्स्ट् इति अर्थः स्फुट् इत्युक्ते टु बर्स्ट् इति अर्थः BURST बर्स्ट् क्राकर्स् बर्स्ट् तादृशं तादृशं वयम् अर्थं शुभ इत्युक्ते ब्यूटिफुल् इति अर्थः शोभते ब्यूटिफुल् इति अर्थः हर्षति इत्युक्ते हैप्पिनेस् आनन्दं यथा मोदति रिजॉयस् हैप्पी वृत् इत्युक्ते एक्सिस्ट् वर्तते इत्युक्ते एक्सिस्ट् अस्ति इति अर्थः वर्धते इस् ग्रो वर्धते इत्युक्ते टु ग्रो टु ग्रो धन्यवादः महोदय तुदादिगणे गुणः न भवति अतः स्फुर् स्फुर् इत्युक्ते थ्रोब् नेत्रं स्फुरति eyes sometimes it will it will throb right so स्फुरति तुद् इत्युक्ते टु कास् पेन् तुदति नुद् इत्युक्ते टु पुष् नुद् नुदति वयं यदा कंप्यूटर् मध्ये क्लिक् कुर्मः तत्र क्लिक् इत्यस्य अर्थः नोदति क्षम्यतां नुदति अत्र नोदनं करोतु नुदतु कंप्यूटर् मध्ये नुदतु इत्युक्ते क्लिक् तस्मिन् अर्थे अपि भवति
क्षिप् इत्युक्ते थ्रो, Throw. क्षिपति, बालकः कन्दुकं क्षिपति, लिखति, मिलति, विश् इत्युक्ते टु एण्टर्, प्रविशति, सृज् इत्युक्ते टु भगिनी क्रियेट्। तुदति and तुदति once again भगिनी किं भगिनि? तुदति इत्यस्य अर्थं तुद् धातु तुदति इत्युक्ते टु कास् पेन् ओके टु इरिटेट् इत्यपि अर्थः भवति। टु इन्जूर्, टु हर्ट्, तादृशम्। सृज् इत्युक्ते टु क्रियेट्, ब्रह्मः सृजति। स्पृश् इत्युक्ते टु टच्, अम्बा कुसुं स्पृशति। ये सर्वे अपि तुदादिगणस्य धातवः। स्फुर् तत्र गुणकार्यं न भवति, केवलम् अत्र स्फुर् इति धातुः स्वीकृत्य विकरणप्रत्ययः तिङ् प्रत्ययः योजयित्वा स्फुरति इति भवति। तादृशमेव अन्येषु धातुषु अपि। नुद्, नुद् योगः अयोगहति, नुदति। क्षिप् योगः अयोगहति, क्षिपति। लिक् योगः अयोगहति, लिखति। मिल् योगः अयोगहति, मिलति। तादृशम्। किमपि संशयः अस्ति वा? स्पष्टं वा? स्पष्टमेव महोदय। अस्तु, अत्र एक्सेल् शीट् अस्ति, एकवारं वयं पश्यामः। तत्र बादिगणस्य तुदादिगणस्य धातुः तत्र सन्ति। अत्र पश्यन्तु, गुणकार्यं केवलम् इकारः ईकारः उकारः ऊकारः ऋकारः ऋकारः एव भवति। तत्र धातवः अपि बहवः न सन्ति। अत्र हलन्तधातौ एव बादिगणे बहवः सन्ति। अत्र अजन्तगणे अजन्तधातः केवलं अत्र 93 एव सन्ति। अन्ये सर्वे अपि हलन्तधातवः। अत्र बादिगणे 1166 धातुः सन्ति, तेषु केवलं 93 धातुः एव सन्ति अजन्तधातौ, अन्ये सर्वे अपि हलन्तधातवः एव सन्ति। अत्र गुणकार्यं वयं जानीमः, जि अतः एव जयति इति भवति। किमपि एकं धातुं स्वीकुर्वन्तु, तादृशमेव अन्ये सर्वेषु धातुषु भवति। उदाहरणार्थं जि धातु स्वीकुर्वन्तु, इकारान्तः अस्ति चेत् तत्र सर्वेषु इकारान्तधातुषु तादृशमेव भवति। आत्मनेपदी इत्युक्ते अन्ते ते भवति, तावदेव। जि जयति, क्षि क्षयति, श्री श्रयति। तत्र कमेण्ट् मध्ये अस्ति तस्य अर्थः कः इति। स्मि इत्युक्ते टु स्मैल् अ बिट्, क्षि इत्युक्ते टु डीके, श्री इत्युक्ते टु सर्व्। ईकारान्तधातुः तुदादिगणे नास्ति एव। ईकारान्तधातुः तुदादिगणे नास्ति, केवलं वादिगणे अस्ति। तदपि केवलं धातुः द्वयमेव अस्ति, नी धातुः डी धातुः, तावदेव। अतः सरलः एव किल। ईकारान्तधातुः इत्युक्ते वादिगणे केवलं धातुद्वयमेव अस्ति, नी नयति, डी डयते। ऊकारान्तः 20 धातवः सन्ति, किन्तु अहं केवलं किञ्चित् प्रसिद्धधातुम् एव स्वीकृतवती। अत्र श्रु इत्युक्ते स्रवति, इत्युक्ते ऊजस् औट् इति अर्थः। घटात् जलं स्रवति। फ्लो इत्युक्ते टु फ्लोट् इति अर्थः भवति। पुष्पाणि तडागे प्लवन्ते इत्युक्ते द फ्लवर्स् आर् फ्लोटिङ्ग् इन् द पाण्ड् आर् लेक्, तादृशम् अर्थः भवति। श्रो धातुः किञ्चित् भिन्नरूपं भवति। श्रो शृणोति इति वयं जानीमः, किन्तु अत्र पश्यन्तु, ऊकारः अन्ते अस्ति, अतः व इति भवति, किन्तु श्रो धातुः तादृशं नास्ति।
किञ्चित् भिन्नकार्यं तत्र भवति, भिन्नसूत्रमस्ति। किन्तु इदानीं जानन्तु श्रू धातुः अपि वादिगणस्य धातुः उकारान्तधातुः। ऊकारान्तधातुः केवलं 3 एव सन्ति वादिगणे, भूधातु, फूधातु, मूधातु। तत्रापि भूधातुः भवति, परस्मैपदी इत्यनेन तत्र अन्ते ति अस्ति। पूधातु, मूधातु आत्मनेपदी धातवः, अतः पवते, भवते इति अस्ति, क्षम्यतां, मवते इति अस्ति। किन्तु तद् रूपम् अत्र पश्यन्तु, भू इत्युक्ते भव, पू इत्युक्ते पव, मू इत्युक्ते मव। अतः किमपि एकं धातुं स्वीकृत्य तस्य रूपं किम्, एकमेव धातु स्वीकुर्वन्तु, तदनन्तरम् अन्ये सर्वे धातवः वयं ज्ञातुं शक्नुमः रूपं किमर्थं भवति इति। अत्र अपवादः भवति एव, यथा अत्र श्रू धातौ किञ्चित् भिन्नरूपं भवति, किन्तु 98% अत्र एकमेव पैटर्न भवति। अपवादः केवलं 2% एव भवति। ऋकारान्त धातुः अपि अत्र 17 धातु सन्ति अत्र। स्मृ, भृ, हृ, धृ, सृ। अत्र पश्यन्तु, स्मृ इत्युक्ते स्मर, भृ इत्युक्ते बर, हृ हर, धृ धर, सृ सर। अत्र पैटर्न एकमेव अस्ति। अतः इकारान्त धातु इत्युक्ते जी धातु स्वीकुर्वन्तु। ईकारान्तः इत्युक्ते केवलं द्वयमेव अस्ति अत्र, नी डी इति। नी इति परस्मैपदी धातुः, अतः अन्ते ति अस्ति। धी इत्युक्ते अत्र आत्मनेपदी धातुः, अतः अन्ते ते इति अस्ति। अतः एकः परस्मैपदी धातुः, एकः आत्मनेपदी धातुः अस्ति ईकारान्ते। अत्र उकारान्तः 20 धातवः सन्ति, किन्तु वयम् एते धातवः एव प्रयोगः बहवः कुर्वन्ति इति कारणेन तदेव अहं स्वीकृतवती। ऊकारान्तः भू पू धातुः एव प्रसिद्धः। मू धातुः जानन्तु, मू इत्युक्ते टु टै, टु गेट् स्टक् इति अर्थः। ऋकारान्ते एव अत्र 17 धातु सन्ति। तत्रापि स्मृ धातु वयं जानीमः, हृ धातु, दृ धातु, सृ धातु, एते सर्वे एव वयं सम्यक् जानीमः किल। स्मृ धातु इत्युक्ते किम्, अर्थः कः? स्मरति इत्युक्ते to remember. To remember. बृ धातु इत्युक्ते जानामि, वदति। बृ धातु इत्युक्ते to talk, ब्रूहि, is there no? to fill इत्यपि अर्थः अस्ति, to nourish तादृशम् अर्थः भवति। भरति इत्युक्ते to fill इत्यपि एकः अर्थः, to nourish इत्यपि एकः, यथा push इत्युक्ते nourishment तादृशमेव बृ अपि। हृ, हृ इत्युक्ते to kill happiness. no, hृ is harsh. no, हृ इत्युक्ते harati. Harati is to kill. Yeah, harati is to kill. Yeah. I thought it was harsh. Harsh is harshati. harsh eva happiness, to rejoice, happy iti arthah. Dhr, to carry or wear. no, dharati. Dharati, yeah. To you know, to bear, to bear. Abharanan dharati, to wear. To wear. To wear and also to bear, right? To bear. To bear. Dvayamapi. Yeah. Sra dhatuhu? Movement, moves. Sarati. Nadi sarati इत्यपि वयं वक्तुं शक्नुमः। अस्तु, अत्र ऋकारान्तः केवलं 3 एव सन्ति, किन्तु तत्रापि वयं तृ धातुः एव सम्यक् जानीमः। तृ इत्युक्ते टु स्विम्, टु क्रॉस् इति अर्थः, द्वयमपि भवति।
बालकः नौकया नदीं तरति इत्युक्ते यूसिंग द बोट द बॉय क्रॉसेस द रिवर इति अर्थः। बालकः समुद्रे तरति इत्युक्ते ही इज स्विमिंग इन द ओशन इति अर्थः। अतः तरति इत्युक्ते टू क्रॉस इति अपि अर्थः भवति, टू स्विम इति अपि अर्थः भवति। अस्तु, तादृशं वयं केवलम् अत्र गुणकार्यं विषये दृष्टवन्तः। तत्र भ्वादिगणे तुदादिगणे गुणकार्यं न भवति, किन्तु अत्र इकारान्तः धातुः सन्ति, किन्तु तेषां प्रयोगः अधिकः नास्ति। अत्र रि इत्युक्ते टु गो इति अर्थः, पि इत्यपि गो इति अर्थः, धि इत्यपि टु गो टु पोसेस् टु होल्ड् इति अर्थः, किन्तु प्रयोगे एतावता अहं न दृष्टवती। प्रयोगे तेषां प्रयोगः अहं न दृष्टवती एतावता। अतः इकारान्तः धातुः सन्ति तत्र तुदादिगणे अपि। ईकारः किमपि नास्ति, उकारः अपि तादृशम् एव। उकारः धातवः सन्ति, किन्तु प्रयोगे किमपि अहं न प्रयोगं कृतवती, प्रयोगे किमपि अहं न दृष्टवती। गुवति, गुवति इत्युक्ते टु एक्स्क्रीट् इति अर्थः। ध्रुवति इत्युक्ते टु बि फर्म् फिक्स्ड्। कुवते इत्युक्ते टु स्पीक् लौड्लि, तादृशमस्ति। ऊकारान्तः अपि किमपि धातुः अहं न पूर्वं न दृष्टवती एव। नु, धु, कु, सु ये सर्वे अपि सन्ति, किन्तु प्रयोगे न। यथा अहं भूधातुः, पूधातुः ये सर्वे जानामि, किन्तु एतत् किञ्चित् नूतनमेव। तदनन्तरं ऋकारान्तः, तत्रापि मृ धातुः वयं जानीमः, इत्युक्ते टु डै, म्रियते, तद् तुदादिगणस्य धातुः मृ धातुः। तदनन्तरम् अन्ये सर्वे नूतन धातुः एव। गृ धातुः, ऋकारान्त गृ धातुः इत्युक्ते टु स्वालो, तद् सर्पः, मूषकं, गिरति। सो गृ धातुः प्रयोगे अस्ति। अतः तुदादिगणे वयं धातुः इति पश्यामः चेत् ऋकारान्त गृ धातुः अस्ति, ऋकारान्त मृ धातुः, तद् बहवः प्रयोगे सन्ति एव। तदनन्तरम् इदानीम् अकारान्त धातुः अत्र भ्वादिगणे अपि नास्ति, तुदादिगणे अपि नास्ति, किमपि गणे नास्ति, केवलं चुरादिगणे एव अस्ति अकारान्त धातुः, कत, घन। अतः तुदादिगणे भ्वादिगणे नास्ति। आकारान्तः धातुः केवलं भ्वादिगणे अस्ति, किन्तु अत्र आकारान्त धातौ एकः विषयः अस्ति, सर्वेषु धातुषु आदेशः भवति, धातोः आदेशः भवति। पा स्थाने पिब् इति आदेशः भवति, अतः एव पिबति। अत्र सूत्रम् अस्ति तस्मिन् विषये। ग्रा, तत्रापि जिग्र इति आदेशः भवति। द्मा, तत्रापि दम् इति आदेशः भवति। सा, तत्रापि तिष्ठ इति आदेशः भवति। अतः आकारान्त धातौ तत्र आदेशः एव बहवः सन्ति। अतः पा पिबति, ग्रा जिग्रति इत्युक्ते टु स्मेल्, धमा इत्युक्ते टु ब्लो। कृष्णः शङ्खं धमति, द कृष्ण इस् ब्लोयिङ्ग् द काञ्च्, धमति इत्युक्ते टु ब्लो। सा इत्युक्ते तिष्ठति। अतः तत्र नूतनविषयः इत्युक्ते धातोः आदेशः एव तत्र भवति आकारान्त धातौ। केवलं 9 धातुः एव तत्र सन्ति, तेषु एतदेव प्राधान्यकप्रयोगः अस्ति इति तेषामेव अहं स्वीकृतवती। तदनन्तरम् एकारान्त धातुः 6 सन्ति, किन्तु तत्रापि वे ह्वे एतदेव
बहवः प्रयोगे सन्ति, अधिकप्रयोगे सन्ति। वे इत्युक्ते वयति इत्युक्ते टु वीव् और टु निट् इति अर्थः। देन् हिवे इत्युक्ते टु काल्, अहम् आह्वयामि, ऐ विल् काल् यू, तादृशम्। अत्र हिवे इत्युक्ते टु इन्वैट्, टु काल् और टु कम्पीट् आल्सो भवति, टु चेलेञ्ज् इट् आल्सो तस्मिन् अर्थे अपि भवति। अतः हिवे इत्युक्ते टु कम्पीट्, टु चेलेञ्ज्, टु काल्, टु इन्वैट्, सर्वे अपि। तदनन्तरम् अत्र ऐकारान्त धातुः ग्लै, द्यै, रै, गै, त्रै। तत्रापि वयं द्यै सम्यक् जानीमः। ध्यायति इत्युक्ते टु मेडिटेट्, गै इत्युक्ते गायति, सिङ्गिङ्ग्, त्रै इत्युक्ते त्रायते इत्युक्ते टु प्रोटेक्ट्। ग्लै धातुः विरलः एव, टु बि टयर्ड्, एक्सास्टेड्, तस्य प्रयोगः विरलः एव। तादृशं रै अपि। अतः ऐकारान्त धातुः अत्र 26 धातुः सन्ति, किन्तु तेषु अधिकप्रयोगे अस्ति इत्युक्ते दै धातुः, गै, त्रै, एतदेव सन्ति। अत्र एकपि विषयः अस्ति। एकारः ऐकारः धातवः सन्ति चेत् तत्र एचोयवायवः सन्धिकार्यं भवति, गुणः न भवति, किन्तु सन्धिकार्यम् एचोयवायवः भवति ये ऐकारः अस्ति चेत्। अतः उदाहरणार्थं गै धातुः स्वीकुर्वन्तु। अत्र गै योगः विकरणप्रत्ययः, अकारः योगः तिङ् प्रत्ययः, इग् योगः ऐ इति छेदं कुर्मः। ऐ स्थाने आ इति आदेशः भवति एचोयवायवः इत्यनेन। अतः गाय्, तदनन्तरम् अकारः ति योजयित्वा गायति इति भवति। तादृशम् एव अन्येषु धातुषु अपि भवति। एतानि सोपानानि एव। ओकारान्तः औकारान्तः धातवः एव नास्ति। तुदादिगणे एकारान्तः ऐकारान्ते अपि नास्ति, ओकारः औकारान्ते अपि नास्ति। तुदादिगणे केवलं वयं ऋकारः ऋकारः धातुः जानीमः इति मन्ये। मृ धातुः तत्र, तदनन्तरं गृ धातुः। अन्ये सर्वे अपि बादिगणस्य धातुः एव। अजन्त धातौ एतावदेव। किमपि संशयः अस्ति वा? संशयः नास्ति, परन्तु बहवः धातवः सन्ति। न महोदय, अत्र स्मृ धातु भवती जानाति किल? स्मृ, तस्य रूपमपि भवती जानाति एव, स्मरति इति। वयम् इदानीं केवलं स्मरति कथं सिद्ध्यति इत्येव वयं दृष्टवन्तः। अस्तु अस्तु अस्तु। अतः ये सर्वे धातु भवती जानन्ति एव सर्वे, किन्तु तत्र कथं रूपं सिद्ध्यति तावदेव वयं दृष्टवन्तः। तदनन्तरं वादिगणस्य धातुः, केचन धातवः वयं जानीमः। ये जी धातुः इत्युक्ते वयं जानीमः वादिगणस्य धातुः, किन्तु प्लू धातुः न जानामि। केचन जनाः जानन्ति, केचन न जानन्ति। अतः तत्र टेबल् मध्ये एते सर्वे वादिगणस्य धातुः इति जानन्तु, तावदेव। अस्तु अस्तु अस्तु। अत्र त्रु अपि भवती जानाति, तरति जानाति एव, किन्तु वादिगणस्य धातुः वा, तत्र एव विषयः। वादिगणस्य धातुः, तावदेव। तादृशं वयं ये सर्वे धातवः आकारान्त धातवः वयं जानीमः एव। पा इत्युक्ते पिबति इति, किन्तु पिबति कथं सिद्ध्यति? अत्र पा स्थाने पिब् इति आदेशः भवति, अतः पिबति इति भवति। सर्वे धातवः सर्वे जानन्ति एव, किन्तु तत् वादिगणस्य धातुः
तत्र एव विषयः। ये सर्वे अपि बादिगणस्य धातुः, अतः एव तत्र गुणः भवति। गुणः भवति। अस्तु अस्तु। तत्र हलन्तधातोवेव तत्र पश्यन्तु, हलन्तधातौ एकनिमिषम्। अत्र हलन्तधातौ पश्यामः चेत् अत्र तुदादिगणस्य इकारोपदः धातुः सर्वे अपि प्रयोगे अस्ति एव। क्षिप्, लिक्, मिल्, विश्, इश्, ये सर्वे अपि वयं जानीमः एव धातुः ये सर्वे सन्ति इति, धातवः सर्वे सन्ति इति। किन्तु तुदादिगणस्य धातुः अत्र क्षिप् क्षिपति एव अस्ति, तत्र गुणः न भवति इति कारणेन। तादृशं लिक् इत्युक्ते लिखति वयं सर्वे जानीमः, किन्तु किमर्थं तत्र लिक् लिखति गुणः न भवति? किमर्थं? तुदादिगणस्य धातुः, तावदेव। अत्र वादिगणे इकारोपदधातुः विरलः एव अस्ति, किन्तु प्रयोगे अहं किट् पिट् अपि प्रयोगे कुत्रापि न दृष्टवती, किन्तु वयं जानीमः तत्र किमपि धातुः अस्ति इति कारणेन तद् द्वयमपि अहं स्वीकृतवती, तावदेव। अत्र तुदादिगणस्य धातुः एव अधिकप्रयोगे अस्ति इकारोपदः विषये। एकनिमिषम्। सर्वे अपि इकारोपदधातुः इत्युक्ते वादिगणस्य धातुः इति प्रयोगे अधिकं नास्ति, किन्तु क्षिप्, लिक्, मिल् विषये सर्वे अपि वयं प्रयोगं कृतवन्तः पूर्वं। तत् सर्वे अपि तुदादिगणस्य धातुः। तादृशमेव तुद्, नुद्, तृट्, स्फुर्, ये सर्वे अपि तुदादिगणस्य धातुः। ऋकारान्तः अपि कृष्, तृप्, ये सर्वे अपि तुदादिगणस्य। अकारोपदः केवलं लज्, प्रच् वयं जानीमः, प्रच्, तत्रापि प्रच् विषये अपि किञ्चित् भिन्नकार्यं भवति, अतः एव प्रच् पृच्छति इति अस्ति। लज् लजते इति अस्ति। त्वच् अपि तत्र केवलं विकरणप्रत्ययः तिङ्प्रत्ययः योजयित्वा त्वचति इति भवति। लज् अपि लज् योगः अयोगः ते, किन्तु प्रच् तादृशं नास्ति, तत्र किमपि भिन्नकार्यं भवति, अतः प्रस्थाने पृ इति आदेशः भवति, अतः पृच्छति इति अस्ति। यथा श्रु धातुः शृणोति, तादृशं प्रच् पृच्छति। द्वयोः धातोः अपि किमपि भिन्नकार्यं भवति। एतत् एक्सेल् स्लैड् अपि गूगल् अहं सर्वमपि शेर् करोमि। धन्यवादः महोदय। अर्थमपि दत्तं कुत्रापि अत्र किमपि एतत् सर्वे जानन्ति किल। मुद् इत्युक्ते हैप्पिनेस्, द्युत् इत्युक्ते लैट् इति अर्थः। विद्युत्, लैट्निङ्ग् अस्ति किल, विद्युत्। एतत् सर्वे जानन्ति। शुभ् इत्युक्ते ब्यूटिफुल्, स्फुट् इत्युक्ते बर्स्ट् इति अर्थः। पुष् नरिश्मेण्ट्, रुह् इत्युक्ते आरोहणम् अवरोहणं, तत् स्मरन्तु। रोहति इत्युक्ते क्लैम्बिङ्ग् इति अर्थः। बुद् इत्युक्ते बोधति, टु लर्न्, टु नो, टु अण्डर्स्टाण्ड्। ब्रिड्ज् इत्युक्ते टु फ्रै इति अर्थः। अहं योजयामि, ब्रिड्ज् धातु अहं योजयामि। एतत् सर्वं जानन्ति इति मन्ये। अकारोपदः पच्, चल्, चर्, एतत् सर्वं प्रसिद्धः धातवः एव, अतः अहम् अर्थं न दत्तवती। तत्र स्वाद् इत्युक्ते टु टेस्ट्। भाक्, काट्, भ्राज्, ये सर्वे अपि राज्, चत्वारः धातवः अपि अर्थः समानमेव, टु शैन्, टु ग्लो इत्येव। भास्, काश्, काश् इत्युक्ते प्रकाशते। भ्राज्, भ्राजते, नक्षत्राणि भ्राजते, राजते, सर्वे अपि। तदनन्तरं बाद् इत्युक्ते टु अफेक्ट् इति अर्थः।
अहम् एतस्य अर्थः अपि योजयामि। ईः इत्युक्ते टु ट्रै, ईहते। अन्ये सर्वे अपि जानन्ति इति मन्ये, अतः अहं न तत्र दत्तवती। कुत्रापि किमपि संशयः अस्ति चेत् पृच्छन्तु। तत्र केवलं टेबल कॉलम अस्ति वादिगणस्य। अकारोपदः, आकारोपदे ये सर्वेषु अपि गुणः न भवति। हलन्तधातौ केवलं ह्रस्व इकारः, ह्रस्व उकारः, ह्रस्व विकारः, अन्येषु सर्वेषु स्वरेषु न भवति। तावदेव वादिगणस्य विषये। ऋकारे किमपि धातुः एव नास्ति। तत्र पश्यन्तु, किमपि संशयः अस्ति चेत् पृच्छन्तु। तत्र गुणकार्यं कुत्र भवति, तदनन्तरं सन्धिकार्यं भवति वा न वा। हलन्तधातौ सन्धिकार्यं न भवति, तत् स्मरन्तु। अजन्तधातौ इकारः, ईकारः, उकारः, ऊकारः, तत्र गुणकार्यमपि भवति, सन्धिकार्यमपि भवति। ऋकारः, ऋकारः अस्ति चेत् केवलं गुणकार्यं। एचोयवायवः इति सन्धिकार्यस्य अवकाशः नास्ति, अतः न भवति। किमपि संशयः अस्ति चेत् पृच्छन्तु। अतः तावदेव धातुविषये। किमपि संशयः अस्ति वा? अनन्तरं सावधानेन पश्यन्तु कः कः धातुः तत्र अस्ति। वादिगणस्य धातुः, तस्य परिचयः आवश्यकम्। अस्तु, सरेमः वा अग्रे? अत्र एक्सेल् शीट् मध्ये केवलं धातुविषये सन्ति, तावदेव। कास् धातु कास् इत्युक्ते कास् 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 इत्युक्ते काफ्। I think in Tamil we have kasu noi. The person keeps coughing. अतः एव नाम इति चिन्तयामि। कास् इत्युक्ते टु काफ् इति अर्थः। ओ अहं योजयिष्यामि केचन। काश् इत्युक्ते टु शैन्, प्रकाशते, प्रकाशते, नक्षत्राणि प्रकाशते। ब्राज् आल्सो इस् द सेम्। सर्वे अपि टु शैन्, टु ग्लो एव। सर्वे अपि बास् आरभ्य राज् पर्यन्तं सर्वेषु धातुषु अर्थः किम् इत्युक्ते टु शैन्, टु ग्लो एव। अस्तु, अग्रे सारयिष्यामः वा? किमपि ऊह् इत्युक्ते टु गेस्, टु गेस्। आह्वयति, is it from there? No, ऊह् is to guess. ऊह् is to guess. ऊहिकर्तु. Oh, Tamil. Tamil. Yes. You can link some of them with the Tamil. Ahvayati, ahvaya. That's What is the dhatu? Hve dhatu. For ahvayati. Hve dhatu. Is that in Churadiga? So is Na hve atra vadigane eva asti kila. Yeah. Astu. Ekaranta dhatuh hve. इत्युक्ते टु काल्, टु इन्वैट्। सन्धिकार्यं भवति तत्र। अत्र सन्धिकार्यं भवति। आह्वयति, आह्वयति। ओके। योगः उपसर्ग। So that's a prefix then. प्रिफिक्स्। यथा अत्र काश्यते प्रयोजयित्वा प्रकाशते इति भवति, तादृशं हवे तस्मात् पूर्वम् आयोजयित्वा आह्वयति। वयति, वे वयति। वयति इत्युक्ते टु वीव्। ओके। तन्तुवायः वयति,
तन्तुवायः इत्युक्ते वीवर्, ओके यवायवः तन्तुवायः वयति, वस्त्राणि वयति, किमपि। किञ्चित् अभ्यासं कुर्मः वा? अस्तु महोदय, अहम् एतत् एक्सेल् शीट् शेर् करोमि, अनन्तरं पश्यन्तु। धातूनां परिचयः आवश्यकम्, अतः अनन्तरं पश्यन्तु। सन्देहः अपि चेत् अर्थविषये अष्टाध्यायी मध्ये अपि तत्रापि आम् आम्, किमपि धातु स्वीकुर्वन्तु, अत्र गत्वा टैप् कुर्वन्तु। अत्र नम् धातुः एव, नो चेत् वे धातुः इति टैप् कुर्वन्ति चेत् तत्र आगच्छति। वे इत्युक्ते किं, टु वेव्, टु स्यू, टु निट्, सर्वे। तदनन्तरं लकाररूपमपि तत्र अस्ति। लकाररूपानां रूपस्य सोपानानि अपि तत्र सन्ति। अत्र अस्ति किल? तत्र प्रक्रिया तत्र पश्यन्तु। तत्र त्रयः तथैव मुख्यः विषयः, वे योगः, शप् योगः, ति। तदनन्तरम् अत्र इव् योगः ये इति भवति, ऐ इति भवति, क्षम्यताम्, ये एव इव् योगः ये तत्र नास्ति, किन्तु वयम् अवगच्छामः किल तत्र वै इति कथं भवति इति। एचोयवायावः इति अस्ति, अतः वकारः योगः ये स्थाने ऐ इति आदेशः भवति, अतः वै। सर्वे सोपानानि सन्ति। that's very nice. अत्र मेन् स्टेप्स् अपि सन्ति, एतद् केवलं मेन् स्टेप्स्। तत्र आल् स्टेप्स् इत्युक्ते सर्वम् आगच्छन्ति। नो सो नीलेश महोदय कृतवान् सर्वे अपि? नीलेश महोदय तदनन्तरं सः एव कृतवान्। God, this is even better than the original Ashtadhyayi. अस्तु, वयम् इदानीं किञ्चित् अभ्यासं कुर्मः, तदनन्तरं किञ्चित् स्पष्टं भवति इति चिन्तयामि। तत्र क्रमेण गच्छामः। अस्तु, जयप्रिया महोदय नास्ति वा? अस्तु, मधुमती महोदय, तदनन्तरं रुक्कु महोदय, तदनन्तरं चैत्रा महोदय। किं वक्तव्यम् इत्युक्ते धातुः दृष्ट्वा अजन्तः वा हलन्तः वा इति वक्तव्यं। तदनन्तरं कस्य गणस्य धातुः, तदनन्तरं तस्य लट् रूपं किं, गुणः भवति वा न वा, सन्धिकार्यं भवति वा न वा, पञ्चविषयाः सन्ति। मधुमती महोदय आरम्भं करोति वा? प्रयत्नं करोतु। खाद्, हलन्त धातु, सम्यक्। तुदादि, तुदादि न, भ्वादिगणस्य धातुः। तुदादिगणे आकारान्त धातुः एव नास्ति, स्मरन्तु। तुदादिगणे आकारान्त धातुः नास्ति, अतः किमपि आकारान्तः धातुः अत्र अभ्यासे भवति चेत् भ्वादिगणस्य धातुः एव। अस्तु, काद् हलन्त धातुः। लट्लकाररूपं खादति। सम्यक्। अत्र ह्रस्व इकारः उकारः ऋकारः अस्ति चेदेव गुणः भवति, अतः अत्र आकारः अस्ति,
गुणः न भवति। गुणः न भवति, न भवति। हम्म, सन्धिः अपि न भवति। सन्धिकार्यं हलन्तधातुः सर्वदा न भवति एव। अतः हलन्तधातुः इत्युक्ते केवलं गुणकार्यं। गुणकार्यं भवति वा न वा। सम्यक्। रुक्महोदय। भूधातुः अजन्तधातुः भ्वादिगणे अस्ति। लट्लकाररूपं भवति। गुणः भवति। सन्धि अपि भवति। सन्धिकार्यमपि भवति। अतः अत्र इकारः ईकारः उकारः ऊकारः अन्ते भवति चेत् गुणकार्यमपि भवति, अजन्तधातौ सन्धिकार्यमपि भवति। चैत्रा महोदय। आं भगिनि। सृ अजन्तं वा हलन्तं वा? अजन्तं भगिनि। सम्यक्। आदिगणे स्रवति इति भवति वा भगिनि? स्रवति इति भवति वा लट्लकाररूपं? स्रवति। सम्यक्, स्रवति। स्रवति तर्हि गुणः भवति तत्र। गणस्य विषये किञ्चित् न जाने भगिनि। गण तु सरलः एव किल। वादिगणे गुणः भवति। अत्र गुणः भवति वा न वा? भवति गुणः भवति। अतः वादिगणे एव। सन्धिकार्यमपि भवति वा? अत्र ऊस्थाने अव् इति आदेशः भवति। अतः सन्धिकार्यमपि सम्यक्। मधुमती भगिनी। अजन्त सृजति। वादिगणे सृजति। गुणः भवति। सन्धिकार्यमपि भवति। सृ इत्यस्य लट्लकाररूपं किं? सृजति। न अत्र ऋकारः अस्ति। अतः कः आदेशः भवति? अतः सरति। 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 सरति is to flow. सम्यक्। गुणः अपि भवति, सन्धिकार्यमपि भवति। रुक्महोदय। क्षिप् इस् हलन्तधातुः सुधादिगणः लट्लकाररूपं क्षिपति। गुणः न भवति। सन्धिकार्यमपि न भवति। हलन्तधातौ संशयः एव मास्तु। हलन्तधातौ सन्धिकार्यं न भवति। केवलं गुणः भवति वा न वा इत्येव ज्ञातव्यं। वादिगणे गुणः भवति, सुवादिगणे न भवति। सम्यक्। चैत्रा महोदय। वादिगणधातु भगिनि नयति इति भवति। अजन्तधातु गुणः भवति, सन्धिः अपि भवति। गुणः अपि भवति, सन्धिः अपि भवति। सम्यक्। अजन्तधातु पिबति। सम्यक्। गुणः भवति, सन्धिकार्यमपि भवति। परन्तु गुणः कथं भवति? अत्र आकारः एव अस्ति किल। आकारान्त
गुणः न भवति गुणः न भवति अत्र पा Arun, स्थाने how पिब् pa इति becomes pib? आदेशः भवति धातोः आदेशः भवति अत्र So तदेव अहं sandhi. दृष्टवती अत्र एकवारं पुनः पश्यन्तु अत्र वादिगणे एव आकारान्त धातुः सन्ति तुदादिगणे नास्ति स्मरन्तु आकारान्त धातुः इत्युक्ते वादिगणे एव अस्ति तुदादिगणे नास्ति तत्र आकारान्त धातुषु अपि पश्यन्तु सर्वेषु धातुषु आदेशः भवति एव अत्र एकं सूत्रम् अस्ति इति कारणेन एकनिमिषम् अत्र पा इति धातुः स्वीकुर्वन्तु तदनन्तरं तस्य लट्लकारे गत्वा तत्र सोपानानि सन्ति किल तत्र एकं सूत्रम् अस्ति अत्र पा शप् ति इत्येव अस्ति आदौ तदनन्तरं पा स्थाने पिब इति आदेशः भवति सूत्रं तत्र अस्ति एतस्य सूत्रस्य कारणेन एव आदेशः भवति पा स्थाने पिब इति तादृशं केवलं पा इति विषये एव न अन्य आकारान्त धातुषु एव सा एव गतिः अत्र पश्यन्तु पा इत्युक्ते पिब इति आदेशः भवति ता इत्युक्ते तिष्ठ इति भवति पा स्थाने पिब आदेशः ग्रा स्थाने जिग्र इति आदेशः ध्मा स्थाने दम् ता स्थाने तिष्ठ इति आदेशः भवति सर्वे दृश् अपि भवति दृश् स्थाने पश्य इति भवति तादृशं दा स्थाने यच् इत्यपि भवति अतः दा धातुः रूपद्वयं भवति ददाति इति भवति यच्छति इति भवति किन्तु यदा यच्छति भवति तद् वादिगणस्य धातुः यदा ददाति इति भवति तद् जुहोत्यादिगणस्य धातुः अतः तत्र एतादृशम् आकारान्त धातुषु एतादृशं भवति सर्वेषु धातुषु तत्र दातादेशः भवति तत् सूत्रं बहु सूत्रं पा for pibati gra for jigrati duma परन्तु the sound the audio is also given dattam there Nilesh Mahodaya Sutrakarah not Sutrakarah but like Vyasa he is doing this अतः स्मरन्तु आकारान्तः धातुः इत्युक्ते केवलं वादिगणे भवति तत्र सर्वेषु धातुषु आकारान्त धातुषु आदेशः भवति little tips here and there good thank you चिन्ता मास्तु अतः पा इति अजन्त धातुः तदनन्तरं वान्त भवती एव वदतु पा धातुः पिबति पिबति वादिगणे पिबति गुणः भवति वा संशयः एव मास्तु सन्धिः अपि न भवति अतः सन्धिः न भवति अतः आकारान्तः अत्र इकारः नास्ति ईकारः नास्ति उकारः नास्ति उकारः नास्ति विकारः नास्ति अतः गुणः न भवति कदापि न भवति गौ कस्याः अवसरः इदानीं मम एव भगिनी अस्तु भगिनि क्षम्यतां वदतु न जाने भगिनी एतद् गायति तस्य लट्लकाररूपम् इदानीं वदतु गै इत्यस्य गायति इति भवति वा गै इत्युक्ते गायति अत्र एक्सेल् शीट् मध्ये अस्ति
अत्र गै इति धातुः अस्ति तत्र इग् योगः ऐ तदनन्तरं विकरणप्रत्ययः तिङ् प्रत्ययः ऐ स्थाने आदेशः भवति अतः स्मरन्तु यदा वादिगणे एव एकारः ऐकारः धातवः सन्ति तुदादिगणे एकारः अपि नास्ति ऐकारः अपि नास्ति ओकारः औकारः किमपि नास्ति तत्र एकारः ऐकारः भवति चेत् वादिगणे तत्र एचोयवायवः भवति गुणः न भवति किन्तु एचोयवायवः भवति एव अतः अत्र गै धातुः सन्धिकार्यं भवति यदा एकारः ऐकारः अस्ति ओकारः औकारः धातुः एव नास्ति अतः चिन्ता मास्तु केवलम् एकारः ऐकारः भवति वादिगणे तत्रापि केवलं सन्धिकार्यं भवति अस्तु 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 अत्र ऐ इति भवति चेत् अतः स्मरन्तु सन्धिकार्यं भवति इति इदानीं वदति वा वादिगणे अस्ति अजन्तधातुः वा हलन्तधातुः वा अजन्तधातु भगिनी अजन्तधातु वादिगणे गायति लट्लकाररूपं भवति नास्ति सन्धिकार्यं भवति सन्धिकार्यं भवति अतः आकारान्तः अस्ति चेत् गुणः अपि न भवति सन्धिकार्यमपि न भवति किन्तु एकारः ऐकारः अस्ति चेत् गुणः न भवति सन्धिकार्यं भवति एव स्मरन्तु अस्तु मम अवसरः भगिनी वदतु भगिनी कित् हलन्तधातु भ्वादिगणे भवति उपधा ईश्वरः सो लट्लकाररूपं केटति गुणः भवति सन्धिः नास्ति सम्यक् सन्धिः न भवति हलन्तधातुः इति कारणेन कदापि सन्धिः न भवति भगिनी क्षम्यताम् I have to leave now so अस्तु भगिनि धन्यवादः भगिनी धन्यवादः महोदय क्रीड हलन्तधातुः वादिगणे लट्लकाररूपं क्रीडति सन्धिः नास्ति गुणः नास्ति किमर्थं गुणः नास्ति ईकारः ह्रस्व ईकारः सम्यक् अस्ति चेत् गुणः भवति उपधावर्णे ह्रस्व इकारः अस्ति चेत् गुणः भवति तत्र दीर्घः अस्ति अतः गुणः न भवति सम्यक् चैत्र महोदय हलन्त धातुः भगिनी हलन्त नुदति इत्येव भवति लट्लकारे नुदति वा नोदति वा भगिनी नुदति एव नुदति तर्हि तत्र गुणः अपि नास्ति कस्य गणः वादिः वा तुदादिः वा नुदति नाट् एबल् टु रिकाल् भगिनी क्षम्यताम् न सरलः एव द्वादिः इत्युक्ते गुणः भवति तुदादिः इत्युक्ते गुणः न भवति अत्र गुणः भवति वा न वा गुणः नास्ति न भवति भगिनी अतः तुदादिगणः तुदादिगणः
सन्धिकार्यं भवति वा? नास्ति भगिनि। नास्ति। अस्तु, सम्यक्। हलन्त धातु एधति एधते इति भवति आत्मनेपदी। एधते आत्मनेपदीरूपं। टु ग्रो इति अर्थः। कस्य गणः? नाट् श्योर्, सन्धिः नास्ति, गुणः अपि नास्ति, हेन्स् टु धातु। न तादृशं वयं न वक्तुं शक्नुमः। गुणः न भवति चेत् अत्र एकारः अस्ति किल, गुणः कदा भवति? कदा इकारः उकारः ऋकारः अस्ति चेत्। किन्तु एकारः अत्र तुदादिगणे अपि भवितुम् अर्हति, वादिगणे अपि भवितुम् अर्हति। किन्तु विषयः किम् इत्युक्ते तत्र तुदादिगणे किमपि धातुः एव नास्ति। एकारान् क्षम्यताम्, अत्र हलन्त धातौ अत्र धातुः एव नास्ति, एकोरोपदः धातुः एव नास्ति। अतः तुदादिगणे स्मरन्तु एतादृशं केवलं ह्रस्व धातुः एव अस्ति। ह्रस्व इकारः अस्ति, इकारोपदः अकारोपदः, इकारोपदः उकारोपदः ऋकारोपदः। दीर्घे सर्वेषु धातुः एव नास्ति तुदादिगणे। अत्र पश्यन्तु, अतः भ्वादि, अतः भ्वादिगणस्य धातुः। भ्वादि तुदादिगणे केवलं ह्रस्वाकारः, ह्रस्व इकारः, उकारः, ऋकारः एव धातवः सन्ति। अन्येषु सर्वेषु धातुः एव नास्ति। अतः एकारो अस्ति चेत् भ्वादिगणस्य धातुः इति वयं ज्ञातुं शक्नुमः। क्षम्यताम्। एतावत् पर्यन्तं वा किमपि अभ्यासः आवश्यकं वा? समयः अस्ति वा? समयः जातः भगिनि। समयः जातः वा? अस्तु। गृहकार्यम् अस्ति वा? अहं दास्यामि। अत्र गूगल् क्लास् रूम् मध्ये अहं स्थापयिष्यामि। तत्र अन्य अभ्यासः अपि सन्ति, किन्तु वयम् अग्रिमसप्ताहे कुर्मः एकवारम्। एतेषां स्लैड्स् अपि प्रेषयति वा भगिनि? गणे भवति सर्वे अपि अत्र अहं विस्मृतवती। अत्र अहं डाक्युमेण्ट् कृतवती, तस्य लिङ्क् अपि अहं प्रेषयिष्यामि गूगल् ग्रूप् मध्ये। किन्तु अहं चिन्तयामि केचन जनाः न सन्ति इति मन्ये गूगल् ग्रूप्स् मध्ये। मधुमती भगिनी, भवती अस्ति वा गूगल् ग्रूप् मध्ये? अहम् इन्वैट् प्रेषितवती। कृपया एक्सेप्ट् करोतु भगिनि। आम्, किन्तु अहम् इन्वैट् प्रेषितवती। एकवारं स्पाम् मध्ये अस्ति वा इति पश्यतु, नो चेत् अहं पुनः प्रेषयिष्यामि। अतः अहम् अत्र सर्वे सन्ति गूगल् डाक्स् मध्ये, क्लास् नोट्स् स्लैड् सर्वमपि सन्ति। तत्र अहं शेर् करोमि। तत्र स्लैड्स्, गतसप्ताहस्य स्लैड् अपि अस्ति, अत्र सर्वे अपि सन्ति। एतस्य सप्ताहस्य स्लैड् अपि अहं तत्र स्थापयिष्यामि। क्लास् 2 वीडियो सन्ति, तदनन्तरं क्लास् 1 वीडियो स्लैड् सर्वे सन्ति। गूगल् क्लास् रूम् मध्ये अस्ति वा? गूगल् क्लास् रूम् मध्ये अहं न स्थापितवती, गृहपाठं स्थापयिष्यामि। स्लैड् डेक् तत्र गूगल् ड्रैव् मध्ये अस्ति वा? न, क्लास् रूम् मध्ये नास्ति। अत्र केवलं गूगल् डाक्स् मध्ये एव सन्ति सर्वे।
भवती पश्यतु तत्र गूगल् ग्रूप्स् इन्वैट् अस्ति वा इति, नो चेत् अहं पुनः प्रेषयिष्यामि, समस्या नास्ति। तावदेव। किमपि संशयः अस्ति वा, किमपि प्रश्नः अस्ति वा? नास्ति भगिनि। भगिनी एषा कक्षा कति सप्ताहपर्यन्तं भविष्यति भगिनि? प्रति सप्ताहे न भगिनि, 20 वीक्स् इति अहं चिन्तयामि। अकर्मक सकर्मक धातु एतस्य विषये अपि भवती कथयति वा भगिनि? न भगिनि, अहं चिन्तितवती न, तस्मिन् विषये अहं न किमपि पाठयिष्यामि। आवश्यकं वा? न, एवमेव पृष्टवती।